जय देव शनिदेवा, सूर्यसुत शनिमूर्ती, तुझी गात कीर्ती. एकमुखे काय वर्णू, शेषान चले स्फूर्ती. जय देव शनिदेवा. पद्मकर श्री आरती ओवाळितो, भानोभावे करुणी सेवा. जय देव शनिदेवा. नवग्रहामधी श्रेष्ठ, पराक्रम थोर तुझा, ज्यावरी कृपा करते, होय रंगाचा राजा. जय देव शनिदेवा. पद्मकर देवा, आरती ओवाळितो, मनोभावी करुणी सेवा. जय देव शनिदेवा. नमः. अक्षतां समर्पयामि. अक्षन्नमीमदन्तयवक्रिया अदूखत अक्षस्वस्वाहा. ॐ शं शनैश्चराय नमः. अलङ्कारार्थे प्रतिष्ठापनार्थे अक्षतानि समर्पयामि. वस्त्रं समर्पयामि, उपवस्त्रं समर्पयामि, पुष्पमालिकां. ये सब कहाँ गया? आप सूट लगाओ, जाओ। हाँ, बहुत अच्छे दिखेगा और ऊपर ये सब कुछ कुछ। नहीं, आओ ना, कुछ नहीं आ रहा था कि मैं दी लगाना हम तो तेरा कि मैं इसको भी रखा। एक क्या चक्षु ॐ शं शनैश्चराय नमः. पुष्पमालिकां समर्पयामि. सेवन्तिका बकुलचम्बकपाटलापेर पुन्नागजादिकर्वीरसालपुष्पैः बिल्वप्रवालतुलसीदलमालतेभिः स्वां पूजयामि जगदीश्वर मे प्रसीद. माल्यादीनि सुगन्धीनि मालोत्यादीनि वै प्रभो, मया कृतान पूजार्थं पुष्पाणि प्रतिगृह्यताम्. धूपं पुष्पमालिकां समर्पयामि. नाना पुष्पं समर्पयामि.